ऋषि दुर्वासाः। ऋषिः दुर्वासाः प्राचीन भारतस्य विख्यातः ऋषिः आसीत्। तस्य मातुः नाम अनसूया तथा च पितुः नाम अत्रिः आसीत्। क्रोधः तस्य स्वभावः आसीत्। सः बहु शीघ्रं क्रोधं कृत्वा शापं ददाति स्म। अतः देवाः अपि तस्मात् भयभीताः भवन्ति स्म। सः शिवपार्वत्योः महान् उपासकः आसीत्। सः इन्द्राय शापं दत्तवान् यत् तस्य शक्तिः नष्टः भवेत्। शिवाय सः शापं दत्तवान् यत् सः तस्य वास्तविकरूपेण विवाहं न कर्तुं शक्नोति। तस्य शापेन कृष्णः वने एकेन सामान्यतीरेण मृतः। लक्ष्म्यै अपि सः शापं दत्तवान् आसीत् यत् सा स्वपत्युः पृथक् भविष्यति। एवमेव सः शापकारणात् अस्माकं धर्मग्रन्थेषु प्रसिद्धः आसीत्। किन्तु तस्य आशीर्वादः अपि बहु विशिष्टः आसीत्। उत्तरप्रदेशे आजमगढ़क्षेत्रे तस्य मन्दिरम् अद्यापि सर्वत्र प्रसिद्धमस्ति।